नारायणीयम् अध्याय 7 हिरण्यगर्भोत्पत्त्यादिवर्णनं शार्दूलविक्रीडितम्। एवं देवचतुर्दशात्मकजगद्रूपेण जातः पुनस्तस्योर्ध्वं खलु सत्यलोकनिलये जातोऽसि धाता स्वयं। यं शंसन्ति हिरण्यगर्भमखिल त्रैलोक्यजीवात्मकं यो भूत्स्फीतरजो विकारविकसन्नानासिसृक्ष रसः त्रिककुब्धाम्ने नमः। सोऽयं विश्वविसर्गदत्तहृदयः सम्पश्यमानः स्वयं बोधं कल्वनमाप्य विश्वविषयं चिन्ताकुलस्तस्तिवान्। तावत्त्वं जगतां पते तपतपेत्येवं हि वैहायसि वाणी मे नमशिश्रवः श्रुतिसुखां कुर्वंस्तपः प्रेरणां पवित्राय नमः। कोऽसौ मामवदत्पुमानिति जलापूर्णे जगन्मण्डले दीक्षुद्वीक्ष्य किमप्यनीक्षितवता वाक्यार्थमुत्पश्यता। दिव्यं वर्षसहस्रमाप्ततपसा तेन त्वमाराधितस्तस्मै दर्शितवानसि स्वनिलयं वैकुण्ठमेकाद्भुतं। मङ्गलाय परस्मै नमः। माया यत्र कदापि नो विकुरुते भाते जगद्भ्यो बहिष्योकक्रोधविमोहसाध्वसमुखा भावास्तु दूरं गताः। सान्द्रानन्दझरी च यत्र परमज्योतिप्रकाशात्मके तत्ते धाम विभावितं विजयते वैकुण्ठरूपं विभो। ईशानाय नमः। यस्मिन्नाम चतुर्भुजा हरिमणिश्यामावदातत्विषो नानाभूषणरत्नदीपितदिशो राजद्विमानालयाः। भक्तिप्राप्त तथा विधोन्नतपदा दीव्यन्ति दिव्या जनास्तत्ते धाम निरस्तसर्वशमलं वैकुण्ठरूपं जयेत्। प्राणदाय नमः। नानादिव्यवधूजनैरभिवृता विद्युल्लता तुल्यया विश्वोन्मादनहृद्यगात्रलतया विद्योतिता शान्तरा। त्वत्पादाम्बुजसौरभैककुतुकाल्लक्ष्मी स्वयं लक्ष्यते यस्मिन् विस्मयनीयदिव्यविभवा तत्ते पदं देहि मे। प्राणाय नमः। तत्रैवं प्रतिदर्शिते निजपदे रत्नासनाध्यासितं भास्वत्कोटिलसत्किरीटकटकाद्याकल्पदीप्राकृति श्रीवत्साङ्कितमात्तकौस्तुभमणिच्छायारुणं कारणं विश्वेषां तव रूपमैक्षत विधिस्तत्ते विभो भातु मे। ज्येष्ठाय नमः। कालाम्भोदकलाय कोमलरुचिचक्रेण चक्रं दिशामावृण्वानमुदारमन्दहसित स्यन्दप्रसन्नाननं राजत्कम्बुगदारिपङ्कजधर श्रीमद्भुजामण्डलं स्रष्टुस्तुष्टिकरं वपुस्तव विभो मद्रोगमुद्वासयेत्। श्रेष्ठाय नमः। दृष्ट्वा संवृतसम्भ्रम कमलभूस्त्वत्पादपाथोरुहे हर्षावेशवशं वदो निपतितः प्रीत्या कृतार्थी भवन्। जानास्येव मनीषितं मम विभो ज्ञानं तदा पादय। द्वैताद्वैतभवत्स्वरूपपरमित्याचष्टतं त्वां भजे। प्रजापतये नमः। आताम्रे चरणे विनम्रमततं हस्तेन हस्ते स्पृशन् बोधस्ते भविता न सर्गविधिर्भिर्बन्धोऽपि सञ्जायते। इत्याभाष्य गिरं प्रतोष्य नितरां तच्चित्तगूढस्वयं सृष्टौ तं समुदैरयः स भगवन्नुल्लासयोल्लाघताम्। हिरण्यगर्भाय नमः। इति सप्तमदशकं समाप्तम्। श्रीमद्भागवतद्वितीयस्कन्धपरिच्छेदः समाप्तः। नारायण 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 नारायण।